परमजी शक्तितः 2024 जुलाई मासः सफलः अभवत्। अत एव मासिकं परम निवेदनः पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9 परम जी, अस्मिन् परम निवेदने स्वस्यं दिव्यं शक्तिं ददातु। जुलाई मासे मम कृते च पितृवाय कृते लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनय व्ययः तत्कुरु। धनस्य सम्यक् उपयोगः करणीयः। पितृवाय प्रचारः अहम् अपि व्ययं करिष्यामि। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सन्मुखे च सर्वदा विनयशीलः भविष्यति तथा च पितृवाय कृते समयं गृह्णामि। चार्टर्ड अकाउंटेंट इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि पितृवाय कक्षायां भागं गृह्णामि। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। जुलाई मासे यत् पत्र करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु, यशः ददातु। अहम् अतीव उत्तमं पितृवाय अभियानकः भवितुम् इच्छामि। अस्माभिः परमजीस्य प्राणिनः अन्वेष्टव्यः। मिशन समृद्धि पितृवाय शक्ति अंतर्गत मम क्षेत्रस्य अन्तः सप्ताहे 1तः 10 घण्टापर्यन्तं जनानां कृते गुड्लक् पत्रकार्ड GLPC प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमदिने च मम प्रचारकार्यस्य सूचना डॉक्टर अजिताय करिष्यामि। अहं कृषकां वक्ष्यामि। पितृवाय शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः पितृवाय इत्यस्य प्रचारार्थ साहसं ददातु। पितृवाय इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः पितृवाय कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। जुलाई मासे अस्मिन् वर्षा ऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधक शक्तिः च वर्धते। अतिसारः न स्यात्। वर्षाजन्यरोगाः न भवेयुः। यदि रोगाः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमे रविवासरे रोगनिवारण पितृवाय कक्षायां भागं गृह्णामि। मनः च मम कृते पितृवाय कृते सुखी कुरु। अहं नित्यं परम योगं करिष्यामि। प्रतिदिनं त्रिवारं परम योगं च त्रिवारं वा अधिकवारं विशेष परम योगं च करिष्यामि। सद्बुद्धि वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पितृवाय सार्वजनिक कार्यमपि कर्तव्यं। शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। जुलाई मासे पितृवाय इत्यस्य तार्किक प्रचारार्थ विशेष बुद्धिं शक्तिं च ददातु। अहं जनान् वक्ष्यामि, तेषाम् ईश्वरं धर्म प्रति विश्वासं कुर्वन् भवः। परन्तु पितृवाय इत्यस्य शक्तिना यत्किमपि लम्बितं कार्यं सम्पन्नं भविष्यति। व्याधितः मुक्तिं प्राप्स्यति। आयस्य वृद्धिः च भविष्यति। दैनिकं च साप्ताहिकम् ऑनलाइन पितृवाय कक्षा पितृवाय THF अथवा अन्य शाखा चेनलेषु पितृवाय कक्षायां भागं गृह्णाति। सम्पूर्ण देशे च विश्वे
विपत्तो वसन्तः जनानां कृते गुड्लक् पप्रकार्ड् अर्पयिष्यामि। पप्र परमयोगं च पाठयिष्यामि। अहं जनान् पृथ्वीवाय इत्यस्य त्रीणि महान् सूत्राणि वदन एव भविष्यति। एकं सत्यं, पृथ्वीवाय कार्याणि सम्पादयति। विश्वे एतादृशी विधिः नास्ति यस्मिन् पृथ्वीवाय शक्तिः कार्य न कृतवती। द्यौ पात्रता, प्रामाणिकता, आज्ञापालन, वीरता। हसन भव मां हसन भव। पृथ्वीवाय कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। त्रय जयघोष। उपदेशं विना मोक्षः नास्ति। मम कुले शान्ति सुखं च भवतु। मया अनावश्यक क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं संगति प्रदत्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धि ददातु। बालकान् सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु। पृथ्वीवाय शिक्षयतु। अहं प्रतिदिनं कुशलं छात्रं परं निवेदनं पाठयिष्यामि। परं विद्यामन्त्रदीक्षां च प्रदास्यामि। गृहे धनवृद्धिहेतु परं लक्ष्मीमन्त्रदीक्षा अपि गृह्णामि। पृथ्वीवाय गर्भगीता पठयिष्यति। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोष हरे। पनोति ग्रहाणां दुष्प्रभावः। शत्रुस्य दुष्टदृष्टिः। हानिकारक संगतिः। प्रेतात्माः। आर्थिक समस्याः। दुर्घटना। अग्निः। भूकंपः। आंधी तूफान। प्राकृतिक आपदाः। नकारात्मक विचाराः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। इदम् उमरगामं PDME यात्राकक्षायां भागं गृहीत्वा पितृदोषात् मुक्तिं प्राप्तुं सहायकं भवति। गंभीरस्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं पृथ्वीवाय शक्तिना सह पारं करिष्यामि। उमरगामे परमजीनां PDME शक्ति कुंभशक्ति इच्छापूर्ति शक्ति स्थापिताः अस्ति। उमरगाम पृथ्वीवाय केन्द्र गत्वा इच्छा शीघ्रं पूर्णा भवति। उमरगाम PDME अधिक पृथ्वीवाय शक्ति इच्छुक कट्टर पृथ्वीवाय कर्ता परमजी इत्यस्य आदेशानुसार निरंतरं यात्रा करिष्यति। उमरगाम PDME यात्रा कक्षा तथा मासिक विद्यार्थी पृथ्वीवाय कक्षा जुलाई 7 रविवासरे प्रातः 9 वादने समुद्रतट पितृशांति परमयोग। प्रातः 10 वादने PDME केन्द्र कक्षा उमरगाम पृथ्वीवाय केन्द्र आगन्तु। मोबाइल +918849969887 सूचयिष्यति। जुलाई 16 परमजी भक्तिमास। परमजी नूतन संवत् 31 आरभ्यते। परमजी नूतन संवत् 31 परमजी प्रतीक्षिका पूजन पृथ्वीवाय कक्षा प्रातः 7 वादने। अस्मिन् भक्तिमासे उमरगाम PDME भ्रमणं कृत्वा विशेषशक्तिं प्राप्नुयाम्। भक्तिमासम् आगत्य सर्वेषां पृथ्वीवाय ब्लैक दिवसानां माहात्म्यं श्रोष्यामि। यथा योग्यम् अहम् उमरगामेद्यो 12 दिनानि यावत् तिष्ठामि। पृथ्वीवाय शक्तिं च प्राप्स्यामि। गुरुपूर्णिमा पृथ्वीवाय महोत्सव कक्षा जुलाई 21 रविवासरः अपराह्ये 1 वादने। स्थान रुस्तमपुरा SMC कम्युनिटी हॉल सूरत। अहम् अपि यथाशक्ति अस्य बृहत् वर्गस्य आयोजकः भविष्यामि। अहं पृथ्वीवाय पञ्चाङ्गे लिखितान् सर्वान् उत्सववर्ग प्रेमेण आयोजिष्यामि। मासिक शिवरात्रि जुलाई 4। अमावस्या अवरोध निवारण कक्षा जुलाई 5। परमजी जुलूस जुलाई 14। डॉक्टर अजितः यूट्यूबे 2-3 मिनिट यावत् समयस्य वीडियो मध्ये जनानां प्रश्नानाम् उत्तरं दत्तवान्। अहं तत् पश्यामि। जून मासे UK देशे मयूरपञ्चालः
पानीपतनगरे हरियाणा प्रत्युष भट्टः, प्रतापगढ़े उत्तर प्रदेशः प्रभुकर शर्माजी, बदायूनगरे रवीन्द्रपाल सिंहजी इत्यनेन च उत्तमं P3Y प्रचारयात्रायाः आयोजनं कृतम्। उत्तमप्रचारः अभवत्। अहं तस्मात् प्रेरणाम् अपि गृहीत्वा स्वक्षेत्रे P3Y प्रचारयात्रायाः आयोजनं करिष्यामि। जुलै मासस्य प्रारब्धः परमजी भवद्भ्यः अर्पणं। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् अस्य मासिकस्य परम निवेदनस्य बहुधा प्रचारं करिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। P3Y कार्यकर्तॄणां सेवां करिष्यामि। तेषां प्रति सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं करिष्यामि। परमजी आज्ञाम् अनुसरिष्यामि। वर्तमानसमये अपेक्षया अधिकं सुखी, समृद्धं, शान्तं, स्वस्थं, आनन्दितं, शक्तिशाली, विनयशीलं, वीरं च कुरु। P3Y इत्यस्य शक्तिना मम जुलै मासः उत्तमः आसीत्। आवश्यकतानुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल +918160711859 संपर्कं करिष्यामि। पप्रवा 10 कामनापूरितमात्रं परमजी प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि अथवा परमजी प्रति 1 लीटरं जलं वा पुष्पं वा अर्पयिष्यामि। पप्रवा 11 इच्छा पूर्णा भवति तदा अहम् एकस्य व्यक्तिस्य कृते गुड लक पप्रकार्ड इति प्रदास्यामि। एकस्य ऑनलाइन P3Y कक्षायां भागं गृह्यात्। P3Y वेबसाइट p3ythf.com इत्यत्र गत्वा मम चमत्कारिं P3Y अनुभवं वाट्सएप मध्ये 1-2 मिनिट् यावत् प्रेषयन्तु। P3Y परमज्ञान पत्रिका द्वितीयवर्षस्य 4थः अङ्कः मम गृहे P3Y शक्ति इत्यस्मात् महिला विकासः हिंदी गुजराती वितरणं करिष्यामि। अहम् अस्याः पत्रिकायाः वार्षिक सदस्यतां द्वितीयवर्षः गृह्णामि इति मासिक परम निवेदनम् एवं तस्य फलं परमजी भवद्भ्यः अर्पणम्।